नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः 45तमः श्लोकः अहमत्र पठामि। प्रयत्नात् यदमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम्। अतः श्लोकस्य पदच्छेदः प्रयत्नाद् यदमानः योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततः याति परां गतिम्। अनन्तरम् अन्वयः प्रयत्नाद् यदमानः संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततः परां गतिं याति। अन्ते सारांशश्च तीव्रयत्नं कुर्वन् ध्यानयोगी क्रमेण पापरहितः सन् परिशुद्धः भूत्वा अनेकजन्मसु कृताद् योगानुष्ठानात् योगसिद्धिं लब्ध्वा परमगतिं मोक्षं प्राप्नोति इति श्लोकस्य सारांशः। धन्यवादः।